श्रीगुरुभ्यो नमः। कक्ष्याम् आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। श्रीगुरुभ्यो नमः। ह्यः अस्माभिः दृश्यते खलु? नमस्कारः आचार्य। इदानीं न दृश्यते। न दृश्यमानं वा? आम्, इदानीं दृश्यते। तर्हि एतावत्पर्यन्तम् अस्माभिः ह्यः किं चिन्तनं कृतम् इति चेत् तत्र दीर्घग्रहणं कर्तव्यम् इति आक्षेपः कृतः आसीत्। पशुं विद्धं पचन्ति इत्यादिषु दोषः भवति इत्यपि उक्तं। तत्र दोषाः वारिताः। यद्यपि तत्र दोषाः वार्यन्ते तथापि खट्वर्षः मालर्षः इति तत्र दोषापत्तिः वर्तते इति पुनः आक्षेपः कृतः। अतः तर्हि तत्र दोषवारणार्थं किम् उक्तम् इति चेत् यत्र दीर्घग्रहणे क्रियमाणे दोषः नास्ति तत्र दीर्घग्रहणं कर्तव्यम्। यत्र तु दीर्घग्रहणे क्रियमाणे दोषः तत्र दीर्घग्रहणं न कर्तव्यम् इति समाधानं च दत्तं तत्र। सम्यक् वा? इतः परम् अग्रे आक्षेपः पुनः क्रियते। तर्हि कुत्र दीर्घग्रहणे क्रियमाणे दोषः न भवति? किं तैः उक्तम् इदानीम् इति चेत् यत्र दीर्घग्रहणे क्रियमाणे दोषः तत्र दीर्घग्रहणं न कर्तव्यम्। परन्तु यत्र दीर्घग्रहणे क्रियमाणे दोषः न भवति तत्र दीर्घग्रहणं कर्तव्यम् इति उक्तम्। तर्हि तेषां कृते पुनः प्रश्नः क्रियते, कुत्र दीर्घग्रहणं क्रियते चेत् दोषः नास्ति? अतः अग्रे उच्यते क्वच क्रियमाणे न दोषः। कुत्र दीर्घग्रहणे क्रियमाणे दोषः न भवति? सम्यक् वा? अवगम्यमानं खलु? अतः तत् समाधानम् अग्रे उच्यते। पङ्क्तिं पठन्ति वा? समाधानभाष्यं। पठतु भगिनि, पठतु। न भवती पठतु भगिनि। अस्तु। समाधानभाष्यं संज्ञाविधौ वृद्धिरादैच् दीर्घः अदेङ्गुणो दीर्घः इति आक्षेपभाष्यं तत् तर्हि दीर्घग्रहणं कर्तव्यम्। इदानीं तत् प्रति तर्हि कुत्र दीर्घग्रहणे क्रियमाणे दोषः नास्ति इति पृष्टे सति समाधानं दीयते। किमिति? संज्ञाविधौ। संज्ञाविधौ दीर्घग्रहणं यदि क्रियते तर्हि दोषः न सम्भवति। यथा वृद्धिरादैत् दीर्घः इत्यत्र दीर्घग्रहणे दीर्घौ आदेचौ वृद्धिसंज्ञकौ भवतः इत्यर्थः प्राप्यते। सम्यक्? एवमेव अदेङ्गुणः दीर्घः इत्यत्रापि एकार ओकारौ दीर्घौ गुणसंज्ञकौ भवतः इत्यर्थः प्राप्यते। सम्यक्? तर्हि किम् इति चेत् संज्ञाविधिः यत्र तत्र यदि दीर्घग्रहणं क्रियते तर्हि दोषः नास्ति इत्यतः संज्ञाविधौ दीर्घग्रहणं कर्तुं शक्यते, न तु एकादेशविषये। यतः एकादेशः यत्र पूर्वपरयोः स्थाने विधीयते तत्र एकादेशे विषये यदि दीर्घग्रहणं क्रियते तर्हि तत्र दोषाः सम्भवन्ति। यथा अस्माभिः एतावत्पर्यन्तं दोषाः दृष्टाः। सम्यक् वा? अतः एकादेशे विषये दीर्घग्रहणं न क्रियते, अपि तु कुत्र संज्ञाविधौ दीर्घग्रहणं क्रियते तत्र दोषः नास्ति। पश्यन्तु, अदेङ्गुणः इत्यत्र अकारौपि वर्तते। अकार एकार ओकाराणां खलु गुणसंज्ञा। तत्र अकारस्य दीर्घाभावात् तदंशे इदानीं दीर्घः अत्र नान्वेति। अदेङ्गुणः दीर्घः इत्यत्र यद्यपि दीर्घग्रहणं क्रियते तर्हि तद्दीर्घग्रहणं यत् कृतं तद् एकार ओकारे च अन्वयं प्राप्नोति।
अकारे तस्य अन्वयः नास्ति। कुतः इति चेत् अकारः तत्र न दीर्घः इति कृत्वा अदेङ्गुणः इत्यत्र सम्यक्। अतः किं भवति तत्र इत्युक्ते एकार ओकार विषये दीर्घः अन्वयं प्राप्नोति, तेन च यः एकारः ओकारः दीर्घः तस्य गुणसंज्ञा भवति इत्यर्थो प्राप्यते। तेन प्रकृते तैः खट्वर्ष्यः मालर्ष्यः इत्यत्र दोषः दर्शितः आसीत्, सः दोषः वारितः भवति। सम्यक् वा? आचार्ये हम्म। किन्तु अत्र यदा अ इति गुणसंज्ञक वर्णः अस्ति सः तु रपर भूत्वा अर् भवति, तर्हि तस्य तु यदा मात्रा गणनां कुर्मः चेत् एक सार्ध एव भवति खलु? तत्तु विशेषेण सूत्रेण उक्तमिति कृत्वा तथा आदेशः भवति, सः न दोषः। परन्तु पश्यन्तु, तत्रापि इदानीं किं क्रियते अस्माभिः, अकार ऋकारयोः स्थाने आदेशः क्रियते, सत्यं वा? आम् आम्। तर्हि वस्तुतः स्थाने द्विमात्रिकः इदानीं, आम्। तस्य स्थाने सार्धैकमात्रिकः आदिश्यते। अस्तु, तर्हि रेफसंज्ञः अत्रापि आकारः। तर्हि अत्र आन्तर्यतमात् एव वक्तुम् उक्त्वा तत्र दोषपरिहारः कृतः इति। कुत्र दोषपरिहारः? यतोहि अर् इति रेफ ऋकारसदृश तेन आन्तर्यतम स्वीकृतमस्ति वा इति मम आशयः। न, इदानीं पश्यन्तु, तेन अत्र खट्वरिष्यः इति स्थिते आद्गुणः इत्यनेन सूत्रेण किं क्रियते? गुण एकादेशः क्रियते, आम् सत्यं खलु? आम् आम्। इदानीं तर्हि तत्र कः आदेशः भवति इति चेत् गुणवर्णः अकारः एव आदिश्यते। आम् किमर्थम् इति चेत् स्थाने तत्र हकारः खट्व इति वर्तते इति कृत्वा अन्यस्य कस्यापि आम् स्थानसाम्यं नास्ति। आम् स च अकारः उरण्डपरः इत्यनेन किमुच्यते? तत्र यः अकारः आदिश्यमानः सः रपरः आदिश्यते इति उक्तत्वात् सः रपरः आदिश्यते, तावदेव। अस्तु, तर्हि तस्य सम्बन्धः अत्र न स्वीकरणीयः नास्ति नास्ति इति। नास्ति, अत्र तैः आक्षेपः तु कथं अस्तु कृतः अस्ति इत्युक्ते, आदिश्यमानः यः अकारः सः इदानीं पूर्वपरयोः स्थाने आदिश्यमानः इति कृत्वा दीर्घ आदेशः तत्र प्राप्नोति खलु इति तैः आक्षेपः कृतः आसीत्। परन्तु वस्तुतः तत्र किं नास्ति इत्युक्ते दीर्घः नास्ति एव। आद्गुणः इत्यनेन सूत्रेण गुणः गुणे कर्तव्ये दीर्घस्य तु प्राप्तिरेव नास्ति तत्र, यतः दीर्घाकारस्य गुणसंज्ञा नास्ति, सत्यं खलु? तर्हि किं आम् स्यात् इति चेत् विगृहीतस्य एव श्रवणं प्रसज्येत इति उक्तमासीत्। खट्व ऋष्यः इत्येव तत्र उच्चारणं भवति इति आक्षेपः कृतः आसीत्, सत्यं खलु? आम् आम्। तर्हि अतः इदानीं किं तत्र समाधानं दीयते इत्युक्ते, खट्व ऋष्यः इत्यत्र अकारः खलु एकादेशः जायमानः। आम् खट्व ऋष्यः इति स्थिते अकारः खलु एकादेशः जायमानः आद्गुणः इत्यनेन इदानीं। आम् आचार्य। तर्हि सः अकारः अकारविषये तत्र अदेङ्गुणः इत्यत्र अस्माभिः क्षम्यतां, गुणसंज्ञाविधायकसूत्रे दीर्घग्रहणं कृतमस्ति, अदेङ्गुणः दीर्घः इति। परन्तु तत्र यद् दीर्घग्रहणं कृतं तत् केवलम् एकार ओकारे तावदेव अन्वयं प्राप्नोति, अकारविषये न प्राप्नोति। तर्हि अकारः तु यः वर्तते सः इदानीं दीर्घः न, अपि तु ह्रस्वः एव गृह्यते, तेन ह्रस्व अकारस्यैव आदेशः भवति। अतः खट्वरिष्यः इत्यत्रापि ह्रस्व अकारः एव प्राप्नोति, न तु दीर्घ अकारः। तेन च विगृहीतस्य श्रवणं प्रसज्येत इति भवद्भिः यदुक्तं तद्वारितं भवति इति समाधानं दीयते, इष्टं रूपं सिद्ध्यति। आम् आचार्य, तर्हि दिङ्गुणः मध्ये अकार त्यक्तमस्ति, किन्तु
किमस्ति रुधिरादेच् अत्र तु आकारः दीर्घ एव आदेङ्गुणः अस्ति इत्यत्र आचार्य। हा तत्र तत्र ग्रहणं भवति वृद्धिरादेच् दीर्घः इत्यत्र दीर्घः प्रत्येकस्मिन्नपि वर्णे अन्वितः भवति परन्तु अदेङ्गुणः इत्यत्र तावत् अकारे तस्य अन्वयः नास्ति आम् आचार्य स्पष्टम्। तर्हि इदानीं किं कृतं तैः इति चेत् संज्ञाविधौ दीर्घग्रहणं कर्तुं शक्यते तत्र दीर्घग्रहणे क्रियमाणे कोऽपि दोषः नास्ति इति साधितं समाधानं दत्तं सम्यक् वा तदुपरि पुनः इतः परम् आक्षेपः क्रियते भवतु नाम संज्ञाविधौ वा भवद्भिः दीर्घग्रहणं कर्तव्यमिति उच्यमानं खलु तर्हि इदानीं सूत्रे दीर्घग्रहणं कर्तव्यम् अर्थात् वृद्धिरादेच् दीर्घः अदेङ्गुणः दीर्घः इति दीर्घः इत्येव वक्तव्यम् वा इति आक्षेपः सूत्रेषु तर्हि दीर्घग्रहणं कर्तव्यं भवति वा इति आक्षेपः क्रियते पुनः तत्तर्हि दीर्घग्रहणं कर्तव्यम् संज्ञाविधायकसूत्रेषु दीर्घग्रहणं कर्तव्यं वा तर्हि इति प्रश्नस्य आशयः अवगतम् आम् आचार्य। अग्रे पठ्यं पठन्ति वा सिद्धान्ति समाधान भाष्यम् आम् सिद्धान्ति समाधानभाष्यं न कर्तव्यं कस्माद् एव आन्तर्यतः त्रिमात्रचतुर्मात्राणां स्थानीनां त्रिमात्रचतुर्मात्रा आदेशाः न भवन्ति तपरे गुणवृद्धि। इदानीं तर्हि किं क्रियते इत्युक्ते तैः किम् उक्तमस्ति दीर्घग्रहणं तर्हि कर्तव्यं सूत्रेषु कर्तव्यं भवति खलु इति आक्षेपे कृते सिद्धान्तिभिः इतः परं समाधानं दीयते नास्ति दीर्घग्रहणं न कर्तव्यम् किमर्थम् यदि दीर्घग्रहणं न क्रियते यदि दीर्घग्रहणं न क्रियते तर्हि तत्र यदि स्थानी त्रिमात्रिकः उत चतुर्मात्रिकः तर्हि आदेशोऽपि त्रिमात्रिकः चतुर्मात्रिकः एव स्यात् खलु तत् कथं वार्यते इति आक्षेपः इति पुनः सिद्धान्तिभिः समाधानं दीयते न कर्तव्यमिति उक्ते सति यदि भवद्भिः एवम् आक्षेपः क्रियेत कथं स्थानी त्रिमात्रिकः चतुर्मात्रिकः वा तत्र तर्हि आदेशोऽपि त्रिमात्रिकः चतुर्मात्रिकः प्राप्नोति खलु इत्यपि न वक्तव्यं यतः तत्र गुणवृद्धि गुणविधायकसूत्रे पुनश्च वृद्धिविधायकसूत्रे किं कृतमस्ति तपरकरणं कृतं वर्तते सत्यं खलु तपरे गुणवृद्धि तर्हि तपरकरणात् तत्कालस्य भेदानामेव ग्रहणं भवति इत्यतः किं नास्ति नुत त्रिमात्रिकस्य वा चतुर्मात्रिकस्य वा आदेशः एव तत्र न प्राप्नोति स्पष्टम् स्पष्टम् अवगतं खलु भवती पठामि एकवारं न कर्तव्यम् अस्तु तर्हि दीर्घग्रहणं यदि न क्रियते तर्हि कस्मादेव आन्तर्यतः त्रिमात्रचतुर्मात्राणां स्थानिनां त्रिमात्रचतुर्मात्राः आदेशाः न भवन्ति आदेशाः स्युः खलु तत् कथं वार्यते इति आक्षेपः सम्यक् वा कस्मादेव आन्तर्यतः त्रिमात्रचतुर्मात्राणां स्थानिनां त्रिमात्रचतुर्मात्राः आदेशाः न भवन्ति इति चेत् तपरे गुणवृद्धि गुणवृद्धि किं कृतमस्ति गुणवृद्धि तत्र पक्षद्वयमस्ति इदं ज्ञायते खलु गुणसंज्ञाविधायकसूत्रे पुनश्च वृद्धिसंज्ञाविधायकसूत्रे तपरकरणं कृतं वर्तते सत्यं खलु तत्र तत्र पुनः इतोपि परन्तु आक्षेपं कुर्वन्ति ते यद्यपि भवन्तः वदन्ति तपरकरणं कृतम् इति कृत्वा तपरकरणादेव
त्रिमात्रचतुर्मात्रिकानाम् आदेशाः एव तत्र न प्राप्नुवन्ति इति यदि भवन्तः वदन्ति तर्हि तत्र पुनः आक्षेपः क्रियते। किमिति? तपर तपरः इत्यत्र किं समासः द्विधा उच्यते, सत्यं खलु? आम् आम् कः कः समासः? तपरः यस्मात् तात्परः हा यस्मात् हा, तः सम्यक् परः यस्मात् सः अयं तपरः तात परः तपरः इति समासद्वयमुच्यते तत्र। एते इदानीं किम् आक्षेपं कुर्वन्ति इत्युक्ते भवद्भिः किम् उच्यमानमस्ति? तपरः तपरे गुणवृद्धिः पठ्येते, परन्तु तत्र कथं समासः अस्ति? तः परः यस्मात् सः अयं खलु तपरः इति उच्यते। तर्हि एङ् वर्णस्य तपरत्वं वक्तुं शक्नुमः वा? अदेङ् गुणः अत् इति वर्तते तत्र, सम्यक् वा? तर्हि तः परः यस्मात्, कस्मात्? अकारात् परः तकारः वर्तते, सत्यं खलु? आम् आचार्य। तर्हि केवलम् अकारस्य तावदेव ग्रहणं भवति, एङ् वर्णानां ग्रहणं न स्यात्। हा, तर्हि एङ् वर्णविषये तु त्रिमात्रचतुर्मात्राणां स्थानिनां त्रिमात्रचतुर्मात्राः आदेशाः स्युः खलु? आक्षेपः अवगतः वा? आम् आचार्य। एवमेव वृद्धिविषये अपि किमुच्यते? वृद्धिः आत् ऐच्। तर्हि आकारः केवलं तत्र किम् अस्ति? तपरः वर्तते। यतः सः समासः कथं स्वीकृतः अस्माभिः इदानीं? तः परः यस्मात्, आकारात् परः वर्तते तकारः, अतः तः परः यस्मात् सोऽयं तपरः इत्यनेन वृद्धिरादेच् इत्यत्र आकारः गृह्यते, अदेङ् गुणः इत्यत्र अकारः गृह्यते। तर्हि अन्येषां विषये अर्थात् एङ् ऐच् वर्णानां विषये तु दोषः तदवस्थः खलु भवति इति आक्षेपः। स्पष्टं वा? आम् स्पष्टम्। किं वदन्ति पश्यन्तु। ननु च तः परः यस्मात् सोऽयं तपरः इति खलु उच्यते। तर्हि अकाराकारयोः विषये केवलं खलु तपरत्वं वक्तुं शक्यते। एङ् वर्णानां विषये ऐच् वर्णानां विषये तु वक्तुं न शक्यते खलु। तर्हि तत्र कथं दोषः वार्यते इति चेत् अग्रे पुनः उच्यते। समाधानभाष्यं पठन्ति वा? नेत्याः तादपि परः तपरः इति। किं केवलं तः परः यस्मात् सोऽयं तपरः इति तावदेव न उच्यते। किं तर्हि इति चेत् तात् परः यः सः अपि तपरः इत्यनेन एव गृह्यते। तर्हि अत्र बहुव्रीहिः पुनश्च तत्पुरुषः इति समासद्वयम् आश्रियते इति कृत्वा प्रकृते इदानीं किं भवति? वृद्धिरादैच् इत्यत्र अथवा तु अदेङ् गुणः इत्यत्रापि अत् एङ् इति उच्यते चेदपि तात् परः एव एङ् वर्णः वर्तते। एवमेव वृद्धिरादैच् इत्यत्रापि यः ऐच् वर्णाः तेऽपि तपराः एव पठिताः सन्ति। सम्यक् वा? तर्हि तपरत्वं वर्तते एव इति कृत्वा अत्र इदानीं गुणसंज्ञायां दोषः नास्ति। त्रिमात्रचतुर्मात्रिकानाम् आदेशाः अत्र नैव प्राप्नुवन्ति इत्यर्थः प्राप्यते। इदानीं कदाचित् श्रुतं स्यात् एकः शब्दः एकमेव अर्थं खलु बोधयति। एकेन शब्देन एकः एव खलु अर्थः बुध्यते। तर्हि अत्र इदानीं तपरः इत्यनेन कथम् अर्थद्वयम् उच्यमानम्? श्रूयमाणं खलु? आम् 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 श्रूयते। आम् आचार्य। तर्हि तन्त्रम् इति
श्रुतं वा पूर्वं कदाचित् तन्त्रन्यायः इति श्रुतः वा? आमाचार्य। आम् यद्यपि एकः शब्दः किं तन्त्रन्यायेन एकस्य एव शब्दस्य अनेकार्थत्वं स्वीक्रियते। अतः अत्र प्रकृतेऽपि इदानीं तन्त्रन्यायेन किं क्रियते इत्युक्ते एकस्य शब्दस्य उभयत्र शक्तिः ज्ञाप्यते। तत् प्रतिपकारः वदति, पश्यन्तु, तन्त्रन्यायाश्रयणात् एकस्य एव द्विशक्तित्वात् एकशेषाश्रयणाद्वा अनेकार्थाभिधानम् इति भावः। सम्यक् वा? तन्त्रन्यायः पुनश्च एकशेषन्यायः इति न्यायः वर्तते। तेन किं क्रियते? एकेनैव शब्देन अनेकार्थत्वं प्रतिपादयितुं शक्यते। प्रकृतेऽपि इदानीं तपर इत्यत्र तन्त्रन्यायात् अथवा तु एकशेषेण वा किं क्रियते इति चेत् अर्थद्वयं स्वीक्रियते। सम्यक्? आम् आमाचार्य। अग्रे अग्रिमं पठन्ति वा? पुनः आक्षेपः क्रियते। आक्षेपभाष्यं यदि तादपि परस्तपरः हृदोरप् इतिहैव स्यात् यवः स्तवः लवः पवः इत्यत्र न स्यात्। किमुच्यते रुदोरप् इत्यनेन सूत्रेण इति चेत् ऋकारान्तेभ्यः किं भवति? अप्रत्ययः विधीयते। अस्तु वा? अत्रापि तर्हि अस्ति ऋत् इति अस्ति। यदि तात परः तपरः इति भवन्तः यदि वदन्ति तर्हि ऋदोरप् इति सूत्रे दोषः भवति खलु इति आक्षेपः क्रियते इतः परम्। कथं दोषः इति चेत् ऋत् रुदोरप् इति सूत्रमस्ति। अत्र इदानीं तात परः कः वर्तते? अप् अकारः अकारः। इत्युक्ते अत्रापि इदानीं तर्हि तपरकरणं कृतं। तपरकरणात् यत्र इदानीं ह्रस्व उकारान्तः धातुः वर्तते तस्मादेव किं स्यात्? ह्रस्व उकारान्तादेव अप्रत्ययः स्यात्। दीर्घ उकारान्तात् अप्रत्ययः न स्यात्। किमर्थम्? अत्रापि ऋत् इति तपरकरणमस्ति। तात् परः अप्रत्ययः वर्तते अत्र। सम्यक् वा? तर्हि तात्परः वर्तते इति कृत्वा तत्र सूत्रे किं कृतमस्ति? ह्रस्व उकारस्य ग्रहणं कृतम् इति कृत्वा ह्रस्व उकारान्तेभ्यः धातुभ्यः केवलम् अप्रत्ययः स्यात्। तद्भिन्न धातूनाम् अर्थात् दीर्घ धातवः ये सन्ति तेषां न स्यात्। यथा यु मिश्रणे इति धातुः ह्रस्व उकारान्तः वर्तते, तर्हि तस्माद् अप्रत्ययः स्यात्। तत्र यवः इति रूपं साध्यते। एवमेव स्तवः इति ष्टुञ् इति धातुः अपि ह्रस्व उकारान्तः वर्तते। तर्हि अस्मादपि किं स्यात्? अप्रत्ययः स्यात्। परन्तु लवः पवः इत्यत्र लूञ् छेदने पूञ् पवने इति दीर्घ उकारान्तौ धातु वर्तेते इति कृत्वा तत्र न स्यात् अप्रत्ययः। यदि ताद् परः तपरः इति पक्षः स्वीक्रियते तर्हि इति आक्षेपं कुर्वन्ति। अवगतं वा? आम् अस्तु, एतावत् भवतु। इतः परम् अग्रिमं श्वः आरभ्य। अस्तु, अत्र किमपि प्रष्टव्यमस्ति वा? आमाचार्य। अत्र लूय मध्ये तु ऋकार नास्ति खलु आचार्य? लूय धातुः अस्ति न? ऋकारः इत्यनेन तद् ऋ इत्यत्र उकारस्य षष्ठी, उकारस्य ग्रहणम्, उकारान्ते धातूनाम् इत्यर्थः। एवम् उकारान्तधातुना। अस्तु, तर्हि अत्र समापयामः। योगेन आचार्य हा हा क्षम्यताम् आचार्य, गतवर्गस्य हा शङ्का तत्
विधिनियम तत् रात्स्यस् इति विषये मया पृष्टमासीत् आचार्य हा विधिनियम सम्भवे विधिः एव बलीयान् इति अस्ति हा तर्हि तत्र रात्स्यस् इति सूत्रस्य विषये मया शङ्का पृष्टा हा